1, 2, 3. येष वै विभुर्नाम यज्ञः येष वै विभुर्नाम यज्ञः सर्वगुं हवै तत्र विभु भवति सर्वगुं हवै तत्र विभु भवति यत्रैतेन यज्ञेन यजन्ते यत्रैतेन यज्ञेन यजन्ते येष वै प्रभुर्नाम यज्ञः येष वै प्रभुर्नाम यज्ञः सर्वगुं हवै तत्र प्रभुभवति सर्वगुं हवै तत्र प्रभुभवति सर्वगुं हवै तत्र प्रभुभवति सर्वगुं हवै तत्र प्रभुभवति यत्रैतेन यज्ञेन यजन्ते यत्रैतेन यज्ञेन यजन्ते एष वा ऊर्जस्वान्नाम यज्ञः येष वा ऊर्जस्वान्नाम यज्ञः सर्वगुं हवै तत्रोर्जस्वद्भवति सर्वगुं हवै तत्रोर्जस्वद्भवति यत्रैतेन यज्ञेन यजन्ते यत्रैतेन यज्ञेन यजन्ते एष वै पयस्वान्नाम यज्ञः येष वै पयस्वान्नाम यज्ञः सर्वगुं हवै तत्र पयस्वद्भवति सर्वगुं हवै तत्र पयस्वद्भवति यत्रैतेन यज्ञेन यजन्ते यत्रैतेन यज्ञेन यजन्ते एष वै विधृतो नाम यज्ञः येष वै विदुतो नाम यज्ञः सर्वगुं हवै तत्र विधृतं भवति सर्वगुं हवै तत्र विधृतं भवति यत्रैतेन यज्ञेन यजन्ते यत्रैतेन यज्ञेन यजन्ते एष वै व्यावृत्तो नाम यज्ञः येष वै व्यावृतो नाम यज्ञः सर्वगुं हवै तत्र व्यावृत्तं भवति सर्वगुं हवै तत्र व्यावृतं भवति यत्रैतेन यज्ञेन यजन्ते यत्रैतेन यज्ञेन यजन्ते एष वै प्रतिष्ठितो नाम यज्ञः येष वै प्रतिष्ठितो नाम यज्ञः सर्वगुं हवै तत्र प्रतिष्ठितं भवति सर्वगुं हवै तत्र प्रतिष्ठितं भवति यत्रैतेन यज्ञेन यजन्ते यत्रैतेन यज्ञेन यजन्ते एष वै तेजस्वी नाम यज्ञः येष वै तेजस्वी नाम यज्ञः ये सर्वगुं हवै तत्र तेजस्वी भवति सर्वगुं हवै तत्र तेजस्वी भवति यत्रैतेन यज्ञेन यजन्ते यत्रैतेन यज्ञेन यजन्ते एष वै ब्रह्मवर्चसी नाम यज्ञः येष वै ब्रह्मवर्चसी नाम यज्ञः हवै तत्र ब्राह्मणो ब्रह्मवर्चसी जायते हवै तत्र ब्राह्मणो ब्रह्मवर्चसी जायते यत्रैतेन यज्ञेन यजन्ते यत्रैतेन यज्ञेन यजन्ते एष वातिव्याधी नाम यज्ञः येष वातिव्याधी नाम यज्ञः हवै तत्र राजन्योति व्याधी जायते हवै तत्र राजन्योति व्याधी जायते यत्रैतेन यज्ञेन यजन्ते यत्रैतेन यज्ञेन
यजन्ते एष वै दीर्घो नाम यज्ञः एष वै दीर्घो नाम यज्ञः दीर्घायुषो ह वै तत्र मनुष्या भवन्ति दीर्घायुषो वै तत्र मनुष्या भवन्ति यत्रैतेन यज्ञेन यजन्ते यत्रैतेन यज्ञेन यजन्ते एष वै क्लृप्तो नाम यज्ञः एष वै क्लृप्तो नाम यज्ञः कल्पते ह वै तत्र प्रजाभ्यो योगक्षेमः कल्पते वै तत्र प्रजाभ्यो योगक्षेमः यत्रैतेन यज्ञेन यजन्ते यत्रैतेन यज्ञेन यजन्ते